ॐ ब्रजो दुवासी ब्रजो दुवा समयपाध्यायेति ब्रजो दुवा दक्षिणपाद्यं पुनर्वामपाद्यं मन्त्रोच्चारणं द्विजस्य कादेनु कसको वस्र कादेनु कसदोऽक कसदेनु विराजस्य किं नाम कसदोऽक इति मयं स्वयं ब्रयि ऋषीणां च महामुनि नारद उवाच धर्मदुग्धद्विजो धेनु कन्यावत्सगमेव च कन्यापादो विराजस्य यजमानस्य दोऽक हरिक्षेत्र कुरुक्षेत्रं छायाक्षेत्र हिमालय ऋणमोक्ष देवस्थली तिलाहिमा च सङ्गम इति तीर्थसमाख्याता पादप्रक्षालनं कुरु धर्मक्षेत्रं वर्यागञ्च नैशञ्च हिमालय भटेश्वर त्रिमूर्ति च गङ्गासागरसङ्गम प्रियमेलावनं सिन्धुवरणं चैव तु सङ्गम गोकर्णद्वारिका चैव माल्यशाल्यग्राम च नर्मदा गयाकूपसरस्वत्या बद्रीनाथं हिमालय इति तीर्थसमाख्यातं पादप्रक्षालनं कुरु।